नमो भगवते वासुदेवाय। मैत्रेय उवाच तदेवमाकर्ण्य जलेशभाषितं महामनास्तद्विगणय्य दुर्मदः हरेर्विदित्वा गतिमङ्गनारदाद्रसातलं निर्बिबिषेत्वरान्वितः ददर्श तत्राभिजितं धराधरं प्रोन्नीयमानावनिमग्रदंष्ट्रया मुष्णन्तमक्ष्णास्वरुचोरुणश्रिया जहास चाहो वनगोचरो मृगः आहैनमेह्यज्ञमहीं विमुञ्चनो रसौकसां विश्वसृजेजमर्पिता न स्वस्ति यास्यस्य न याममेक्षतः सुराधमासादितसूकराकृते त्वन्नः सपत्नीरभवाय किं भृतो यो मायया हन्त्यसुरान् परोक्षजित् त्वां योगमायाबलमल्पपौरुषं संस्थाप्य मूढप्रमृजे सुहृच्छुचः त्वयि संस्थिते गदया शीर्णशीर्षण्यस्मद्भुजच्युतया ये च तुभ्यम् बलिं हरन्त्रिषयो ये च देवाः स्वयं सर्वे न भविष्यन्त्यमूलाः सतुद्यमानोरिदुरुक्ततोमरैर्दंष्ट्राग्रगाङ्गामुपलक्ष्य भीताम् तोदं वृषन्निरगादम्बुमध्याद्ग्राहाः तः सकरेणुर्यथेभः तन्निस्सरन्तं सलिलादनुद्रुतो हिरण्यकेशोद्विरतं यथाझषः करालदंष्ट्रोशनिनिस्वनोऽब्रवीद्गतः ह्रियां किन्त्वसतां विगर्हितम् सगामुदस्तात्सलिलस्य गोचरे विन्यस्य तस्यामदधात् स्वसत्वम् अभिष्टुतो विश्वसृजा प्रसूनैरापूर्यमाणो विबुधैः पश्यतोरेः परानुषक्तं तपनीयोपकल्पं महागदं काञ्चन चित्रदंशम् मर्माण्यभीक्ष्णं प्रतुदन्तं दुरुक्तैः प्रचण्डमन्युप्रहसंस्तं बभाषे। श्रीभगवानुवाच सत्यं वयं भो वनगोचरा मृगा युष्मद्विधान् मृगये ग्रामसिंहान् न मृत्युपाशैः प्रतिमुक्तस्य वीरा विकत्थनं तव गृह्णन्त्यभद्रा एते वयं न्यासहरा रसौकसाङ्गतह्रियो गदया द्रावितास्ते तिष्ठामहेथापि कथञ्चिदाजौ स्थेयं क्वयामो बलिनोत्पाद्य वीरम् त्वं भद्रथानां किल यूथपाधिपो घटस्वनो स्वस्तय आश्वनूहः संस्थाप्य चास्मान् प्रमृजाश्रुस्वकानां यस्वां प्रतिज्ञान्नातिपिपर्त्यसभ्यः। मैत्रेय उवाच सोऽधिक्षिप्तो भगवता प्रलब्धश्च रुषाभृशम् आजहारोल्बणं क्रोधं क्रीड्यमानो हिराडिव सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः आसाद्य तरसा दैत्यो गदयाभ्यः नद्धरिम् भगवांस्तु गदावेगं विसृष्टं रिपुणोरसि अवञ्चयत्तिरश्चेनो योगारूढ इवान्तकम् पुनर्गदां स्वामादाय भ्रामयन्तमभीक्ष्णशः अभ्यधावद्धरिक्रुद्धः संरम्भाद्दष्टदच्छदम् ततश्च गदया रातिं दक्षिणस्यां भ्रुवि प्रभुः आजघ्ने सतुतां सौम्यगदया कोविदोहनत् एवं गदाभ्यां गुर्वीभ्यां हर्यक्षो हरिरेव च जिगीषया सुसंरब्धावन्योन्यमभिजघ्नतुः तयोस्पृथोस्तिग्मगदा हताङ्गयोः क्षतास्रवघ्राणविवृद्धमन्व्योः विचित्रमार्गांश्चरतोर्जिगीषया व्यभादिलायामिव शुष्मिणोर्मृधः दैत्यस्य यज्ञावयवस्य माया गृहीतवाराहतनोर्महात्मनः कौरव्यमह्यान् द्विषतोर्विमर्दनं दिदृक्षुरागादृशभिर्वृतस्वराड् आसन्नशौण्डीरमपेतसाध्वसंकृतप्रतीकारमहार्यविक्रमम् विलक्ष्य दैत्यं भगवान् सहस्रनेर्जगादनारायणमादिसूकरम् ब्रह्मोवाच एष ते देवदेवानामङ्घ्रिमूलमुपेजुषाम् विप्राणां सौरभेयीनां भूतानामप्यनागसाम्
आगस्कृद्भयकृद्दुष्कृदस्मद्राद्धवरोऽसुरः अन्वेषन्नप्रतिरथो लोकानटति कण्टकः मैनं मायाविनन्दृप्तं निरङ्कुशमसत्तमम् आक्रीडबालवद्देव यथाशीविषमुत्थितम् न यावदेशवर्धेत स्वां वेलां प्राप्य दारुणः स्वां देवमायामास्थाय तावज्जह्यघमच्युता एषा घोरतमा सन्ध्यालोकच्छम्बट्करे प्रभो उपसर्पति सर्वात्मन् सुराणां जयमावह अधुनैषोऽभिजिन्नाम योगो मौहूर्तिको ह्यगात् शिवाजनस्त्वं सुहृदामाशु निस्तरदुस्तरं दिष्ट्या त्वां विहितं मृत्युमयमासादितः स्वयं विक्रम्यैनं वृथे हत्वा लोकानाधेहि शर्मणि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षवधेष्टादशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।